गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। ॐ महागणपतये नमः। ॐ अथवा योरेकादश पुरुषस्यैकादश स्त्रीकस्य प्रभ्राजमानानागुं रुद्राणागस्थाने स्वतेजसा भानि व्यवदातानागुं रुद्राणागस्थाने स्वतेजसा भानि वासुकि वैद्युतानागुं रुद्राणागस्थाने स्वतेजसा भानि रजतानागुं रुद्राणागस्थाने स्वतेजसा भानि परुषाणागुं रुद्राणागस्थाने स्वतेजसा भानि श्यामानागुं रुद्राणागस्थाने स्वतेजसा भानि कपिलानागुं रुद्राणागस्थाने स्वतेजसा भानि अतिलोहितानागुं रुद्राणागस्थाने स्वतेजसा भानि ऊर्ध्वानागुं रुद्राणागस्थाने स्वतेजसा भानि अवपतन्तानागुं रुद्राणागस्थाने स्वतेजसा भानि वैद्युतानागुं रुद्राणागस्थाने स्वतेजसा भानि प्रभ्राजमानीनागुं रुद्राणीनागस्थाने स्वतेजसा भानि व्यवदातीनागुं रुद्राणीनागस्थाने स्वतेजसा भानि वासुकि वैद्युतीनागुं रुद्राणीनागस्थाने स्वतेजसा भानि रजतानागुं रुद्राणीनागस्थाने स्वतेजसा भानि परुषाणागुं रुद्राणीनागस्थाने स्वतेजसा भानि श्यामानागुं रुद्राणीनागस्थाने स्वतेजसा भानि कपिलानागुं रुद्राणीनागस्थाने स्वतेजसा भानि अतिलोहितीनागुं रुद्राणीनागस्थाने स्वतेजसा भानि ऊर्ध्वानागुं रुद्राणीनागस्थाने स्वतेजसा भानि अवपतन्तीनागुं रुद्राणीनागस्थाने स्वतेजसा भानि वैद्युतीनागुं रुद्राणीनागस्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रीढ्वम् अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदस उपदिश्यस्य स्थाने स्वतेजसा भानि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसा भानि अजिराप्रभव उपदिश्यस्य स्थाने स्वतेजसा भानि वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेजसा भानि नर्यापस उपदिश्यस्य स्थाने स्वतेजसा भानि पंक्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसा भानि विसर्पिन उपदिश्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रीढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पि नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पि नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादि नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादि नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतक्रतविद्येते इन्द्रघोषा वो वसुभिः पुरस्तादुपदधताम् मनोजवसो वः पितृभिर्दक्षिणत उपदधताम्
प्रचेतावो रुद्रैः पश्चादुपदधताम् विश्वकर्माव आदित्यैरुत्तरत उपदधताम् त्वष्टावो रूपैरुपरिष्टादुपदधताम् सञ्ज्ञानं वः पश्चादिति आदित्यः सर्वोऽग्निः पृथिव्याम् वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवा ह्यग्ने एवा हि वायो एवा हि इन्द्र एवा हि पूषन् एवा हि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करधिया वायुवश्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्त्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसुवरीः पुत्रवत्त्वाय मे सुता अपाश्न्युष्णिमपारक्षः अपाश्न्युष्णिमपारघम् अपा आघ्रामपचावरतिम् अपदेवीरितोहिता वज्रं देवीरजितागिश्च भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशता भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसम् शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती माते व्योम सन्दृशी योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्दपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति
नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सु नावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेषाभ्यनुक्ता अपागं रसमुदयगं सन् सूर्ये शुक्रगं समाभृतम् अपागं रसस्य यो रसः तं वो गृह्णाम्युत्तममिति इमे वै लोका अपागं रसः ते मुष्मिन्नादित्ये समाभृताः जानुदघ्नीमुत्तरवेदीं खात्वा अपां पूरयित्वा गुल्फदघ्नम् पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्गस्तीर्या तस्मिन् विहायसे अग्निं प्रणयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सु ह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्धस्म वा आहुः षण्डिलाः कमग्निञ्चिनुते सत्रियमग्निञ्चिन्वानः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वानः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नाचिकेतमग्निञ्चिन्वानः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्रियमग्निञ्चिन्वानः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते वैश्वसृजमग्निञ्चिन्वानः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमाशुमग्निञ्चिन्वानः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वान इति य एवासौ इतश्चामुतश्चाव्यतिपाति तमिति यो अग्नेर्मिथुया वेद मिथुनवान् भवति आपो वा अग्नेर्मिथुयाः मिथुनवान् भवति य एवं वेद आपो वा इदमासं सलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवत् तस्यान्तर्मनसि कामः समवर्तत इदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनुक्ता कामस्तदग्रे समवर्तताधि
मानसोरेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतीक्ष्या कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेद स तपोतप्यता स तपस्तप्त्वा शरीरमधूनुत तस्य यन्मागं समासीत् ततोरुणाः केतवो वातरशना ऋषय उदतिष्ठन् ये नखा आह ते वैखानसाः ये वाला आह ते वालखिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतं सर्पन्तं तमब्रवीत् मम वै त्वं मागुंसा समभूत् नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठत् तमब्रवीत् त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अञ्जलिना पुरस्तादुपादधात् एवाह्येवेति तत आदित्य उदतिष्ठत् सा प्राचीदिक् अथारुणः केतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठत् सा दक्षिणादिक् अथारुणः केतुः पश्चादुपादधात् एवाहि वायो इति ततो वायुरुदतिष्ठत् सा प्रतीचीदिक् अथारुणः केतुरुत्तरत उपादधात् एवाहि इन्द्रेति ततो वा इन्द्र उदतिष्ठत् सोदीचीदिक् अथारुणः केतुर्मध्य उपादधात् एवाहि पूषन्निति ततो वै पूषोदतिष्ठत् सेयन्दिक् अथारुणः केतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्याः पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोर्ध्वादिक् या विप्रुषो विपरापतन् ताभ्योऽसुरारक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात् ते पराभवन् विप्रुभ्यो हि ते समभवन् तदेषाभ्यनोक्ता आपोहयद्बृहतीर्गर्भमायन् दक्षं दधाना जनयन्ति स्वयंभुं तत इमेध्यसृज्यन्त सर्गाः अद्भ्यो वा इदं समभूत् तस्मादिदं सर्वं ब्रह्म स्वयंभुविति तस्मादिदं सर्वगुं शिथिलमिवा ध्रुवमिवाभवत् प्रजापतिर्वा वदत् आत्मनात्मानं विधाय तदेवानुप्राविशत् तदेषाभ्यनोक्ता आत्मनात्मानमभिसंविवेशेति विधाय लोकान् विधाय भूतानि विधाय सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजारुतस्य आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति य एवं वेद चतुष्टय्य आपो गृह्णाति चत्वारि वा अपां रूपाणि मेघो विद्युत् स्तनयत्नुर्वृष्टिः तान्येवावरुन्धे आतपति वर्षा गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवर्चस्या आपः
मुखत एव ब्रह्मवर्चसमवरुन्धे तस्मान्मुखतो ब्रह्मवर्चसितरः कोऽप्यागृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तीर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतिरिव आकूजतिरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोर्ध ओजस्वितरः सम्भार्या गृह्णाति ता मध्य उपदधाति यं वै सम्भार्याः अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपदधाति असौ वै पल्वल्याः अमुष्यामेव प्रतितिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणाः केतवो वा तरशना ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेषाभ्यनुक्ता केतवो अरुणासश्च ऋषयो वा तरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा वा आस्ति यावदेतत् यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेव मेघमवरुन्धे अथो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्धिया इति वायुवश्वारश्मिपतयः लोकं प्रणच्छिद्रं प्रणा यास्तिस्रः परमजाः इन्द्रघोषा वो वसुभिरेवा ह्येवेति पञ्चचितय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणयाद्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद अग्निं प्रणयोपसमाधाय तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति अथ हस्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यननुषङ्गं मन्यामहे नानावा एतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वानः
कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वानः कमग्निञ्चिनुते नाचिकेतमग्निञ्चिन्वानः कमग्निञ्चिनुते चातुर्होत्रियमग्निञ्चिन्वानः कमग्निञ्चिनुते वैश्वसृजमग्निञ्चिन्वानः कमग्निञ्चिनुते उपानुवाक्यमाशुमग्निञ्चिन्वानः कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वान इति वृषा वा अग्निः वृषाणौ सर्गस्फालयेत् हन्येतास्य यज्ञः तस्मान्नानुषज्यः सोत्तरवेदिषु क्रतुषु चिन्वीता उत्तरवेद्यागह्यग्निश्चीयते प्रजाकामश्चिन्वीता प्रजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजाः प्रजावान् भवति य एवं वेद पशुकामश्चिन्वीता संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निञ्चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वीता आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेद आमयावी चिन्वीता आपो वै भेषजम् भेषजमेवास्मै करोति सर्वमायुरेति अभिचरकश्चिन्वीता वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति स्तृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वीता एतावद्वा वा आस्ति यावदेतत् यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं कर्षति न धावेत् अमृतं वा आपः अमृतस्यानन्तरिक्यै नाप्सुमूत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यं वाधितिष्ठेत् एतस्याग्नेरनभ्यारोहाय न कूर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निञ्चिनुते य उचैनमेवं वेद इमानुकं भुवनासीषधेमा इन्द्रश्च विश्वे च देवाः यज्ञं च नस्तन्वं च प्रजां च आदित्यैरिन्द्रः सहसीषधातु आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादीन् दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायं भुवाः ये शरीराण्यकल्पयन् ते देहं कल्पयन्तु मा च देख्यास्मतीरिषत् उत्तिष्ठतमास्वप्ता अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सयोषसः युवा सुवासाः अष्टाचक्रानवद्वारा देवानां पूरयोध्या तस्यां हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः विभ्राजमानां हरिणीं
यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मा विवेशापराजिता पराङ्गेत्यज्या मयि पराङ्गेत्यनाशकी इह चामुत्र चान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्त्रयते यद्योषिद्यत्पतिव्रताः अरिष्टं यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रितासश्रितासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरदात् कृष्णिभिः अपेतवीतवि च सर्पतातः ये त्रस्थपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तम् यमो ददात्ववसानमस्मै नृमृणन्तु नृपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारीषु कनीनीषु जारिणीषु च ये हिताः रेतः पीता आञ्जपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलपं पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु स ह्येवास्मि सनातनः इति नाको ब्रह्मिष्टवोरयोधनं पुत्रानापो देवीरिहाहिता विशीर्ष्णीं रुद्रशीर्ष्णीं च अपेतो निर्हृतिगुंहतः परिबाधग्श्वेतकुक्षं निजङ्घगुं शबलोदरं सतान् वाच्यायया सह अग्ने नाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्युं कृत्यां च दीधिरे रथेन किगुं शुकावता अग्ने नाशय सन्दृशः पर्जन्याय प्रगायता दिवस्पुत्राय मेधुषे स नो यवसमिच्छतु इदं वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरन्तद्युयोत मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुपिप्पला ओषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यः पुरुषीणां पुनर्मामैत्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमैतुमा पुनर्द्रविणमैतुमा यन्मेद्यरेतः पृथिवीमस्कान् यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वर्चसे यन्मेरेतः प्रसिच्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अद्भ्यस्तिरोधा जायता तव वैश्रवणः सदा तिरोधेहि सपत्नान्नः ये अपोष्णन्ति केचन त्वाष्ट्रीं मायां वैश्रवणः रथगुं सहस्रबन्धुरं पुरुश्चक्रगुं सहस्राक्षम् आस्थायायाहिनो बलिं यस्मै भूतानि बलिमावहन्ति धनङ्गावो हस्ति हिरण्यमश्वान् असामसुमतौ यज्ञस्य श्रियं बिभ्रतोन्नमुखीं विराजम् सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ शतद्वाट्टारगमन्ता सगुंहार्यन्नगरन्तव इति मन्त्राः कल्पोत ऊर्ध्वं
यदि बलिगुं हरेत् हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूतधिपतये नम इति अथ बलिगुं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयकृस्मः नमस्ते अस्तु मामाहिंसीः अस्मात् प्रविश्यान्नमद्धीति अथ तमग्निमादधीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवस्वः सर्वेषां लोकानामाधिपत्ये सीदेति अथ तमग्निमिन्धीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूस्वाहा तिरोधा भुवस्वाहा तिरोधा स्वस्वाहा तिरोधा भूर्भुवस्वस्वाहा यस्मिन्नस्य काले सर्वा आहुतिर्हुता भवेयुः अपि ब्राह्मणमुखीनाः यस्मिन्नह्नः काले प्रयुञ्जीत परसुप्तजना द्वेपि मा स्म प्रमाद्यन्तमाध्यापयेत् सर्वार्थाः सिद्ध्यन्ते य एवं वेद क्षुध्यन्निदमजानताम् सर्वार्था न सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदये श्रितः तस्मा इममग्रपिण्डं जुहोमि समेऽर्थान् मा विवधीत् मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती माते व्योम सन्तृषी संवत्सरमेतद्व्रतं चरेत् द्यौर्वामासौ नियमः समासेन तस्मिन् नियमविशेषाः त्रिश्रवणमुदकोपस्पर्शी चतुर्थकालपानभक्तः स्यात् अहरहर्वा भयक्षमश्नीयात् औदुम्बरीभिः समिद्भिरग्निं परिचरेत् पुनर्मामैत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीत सञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाः काण्डऋषयः अरण्येऽधीयीरन् भद्रं कर्णेभिरिति द्वेजपित्वा महानाम्नेभिरुदकगुं सग्गस्पर्श्या तस्माच्चार्यो दद्यात् शिवा नश्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा कगुं संवासश्चक्षौमम् अन्यद्वा शुक्लं यथाशक्ति वा एवग्स्वाध्यायधर्मेण अरण्येऽधीयीता तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः
स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्ति।